अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे सप्तमः सर्गः। सवेश्मजालां बलवान् ददर्स्या व्यासक्तवैडूर्यसुवर्णजालां यदा महत्प्रावृषिमेघजालां विद्युत्पनिन्दं सविहाङ्गजालां निवेशनानां विविधा च शाला प्रधानशङ्कायुधचापशालाः मनोहराच्चापि पुनर्विशाला ददर्श वेश्मादृशु चन्द्रशालाः गृहाणि नानावसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपिर्ददर्श स्वबालार्जितानि तानि प्रयत्नानाभिसुमाहतानि मयेन साक्षादिविनिर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतिर्गृहाणि ततो ददर्शोचित्रमेघरूपं मनोहरं काञ्चनचारुरूपं रक्षोधिपस्यात्मबलानुरूपं गृहोत्तमं ह्यप्रतिरूपरूपं महीतले स्वर्गमिव प्रकीर्णं श्रिया ज्वलन्तं बहुरत्नकीर्णं नानातुराणां कुसुमावकर्णं गिरेरिव वग्रं रजसावकीर्णं नारीप्रवेकैरीव्यदीप्यमानं तटिद्भिरम्बोधवद्दर्च्यमानां हंसप्रवेकैरीव वाह्यमानं श्रियायुतं केसुकृतां विमानाम् यदा नगाग्रं बहुधातु चित्रं यदा नवच्च ग्रहचन्द्रचित्रं ददर्श युक्तीकृतमेघचित्रं विमानरत्नं बहुरत्नचित्रं महीकृतपर्वतराजिपूर्णा शैलाकृता वृक्षवितानपूर्णाः वृक्षाकृता पुष्पावितानपूर्णा पुष्पं कृतं केसरपत्रपूर्णम् कृतानि वेश्मानि च पाण्डुराणि तदा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि धन्यानि चित्राणि तदा वनानि पुष्पाह्वयं नाम विराजमानं रत्नप्रभाभिश्च विवर्धमानं वेश्मोत्तमानामपि चोच्यमानं महाकपिस्तत्र महाविमानम् कृता च वैडूर्यमया विहङ्गा रूप्यप्रवालैश्च तदा विहङ्गाः चित्रा च नानावसुभिर्भुजङ्गा ज्याचानुरूपास्तु रागाशुभङ्गाः प्रवालजाम्बूनदपुष्पपक्षा सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षादिव भान्ति पक्षा कृता विहङ्गाः सुमुखाः सुपक्षाः नियुज्यमानस्तु गजासु हस्ता सकेसरा चोत्पलपत्रहस्ताः बभूव देवी च कृतासु हस्ता लक्ष्मीस्तदा पद्मिनि पद्महस्ताः इतीव तद्गृहमिव गम्य शोभनं सविस्मयो नगमिव चारुशोभनं पुनश्च तत्परमसुगन्धसुन्दरं हिमाच्यये नगमिव चारुकन्धरम् ततः सतां कपिरभिपच्य पूजितां चरन् पुरीं दशमुखबाहुपालिताम् अदृश्यतां जनकसुतां सुपूजितां सुदुःखितपतिगुणवेगनिर्जितां ततस्तदा बाहुविदभावितात्मनः कृतात्मनो जनकसुतां सुवत्मनः अपश्यतो भवदति दुःखितं मनः सुचक्षुषु प्रच विचरतो महात्मनः। इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे सप्तमः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे अष्टमः सर्गः। सतस्य मध्ये पवनस्य संस्थितं महद्विमानं मणिवज्रचित्रितं पतप्तजाम्बूनदजालकृत्रिमं ददर्श वीरपवनात्मज कपिः ततः प्रमेया प्रतीकारकृत्रिमं कृतं स्वयं साध्विति विश्वकर्मणा दिवं गतं वायुपदप्रतिष्ठितं व्यराजतादित्यपतस्य लक्ष्मवत् न तत्र किञ्चन्न कृतमं प्रयत्नतो
न तत्र किञ्चिन्न महर्हरत्नवत् न ते विशेषा नियता सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत् तपः समाधान पराक्रमार्जितम् मनः समाधान विचारचारिणम् अनेक संस्थान विशेष निर्मितम् ततस्तुल्य विशेष दर्शनम् मनः समाधाय तु शीघ्रगामिनम् दुरावरम् मारुततुल्यगामिनम् महात्मनां पुण्यकृतां महार्धिनां यशस्विनां रज्ञमुदामिवालयम् विशेषमालम्ब्य विशेष संस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दु निर्मलं विचित्रकूटं शिखरं गिरिर्यथा वहन्ति यं कुण्डलो शोभितानना महाशना व्योमचारा निशाचराः विवृत्त विध्वस्त विशाललोचना महाजवाभूतगणः सहस्रशः वसन्त पुष्कोत्तर चारुदर्शनम् वसन्तमासादापि कान्तिदर्शनम् सपुष्पकं तत्र विमानमुत्तमम् ददर्श तद्वानरवीरसत्तमः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे अष्टमः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे नवमः सर्गः। तस्यालयवरिष्ठस्य मध्ये विपुलमायतम् ददस्य भवनश्रेष्ठम् हनुमान् मारुतात्मजः अर्धयोजन विस्तीर्णम् आयुतं योजनं हि तत् भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलं मार्गमाणस्तु वैदेहीं सीतामायतलोचनां सर्वतः परिचक्राम हनुमानरिसूदनः उत्तमं राक्षसावासं हनुमानवलोकयन् आससाधात लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् चतुर्विषाणैर्द्विरदैस्त्रिविषाणैस्तथैव च परिक्षिप्तमसम्भादम् रक्ष्यमाणमुधायुधैः राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतम् तनन्नक्रमकराकीर्णम् तिमिङ्गलजुषाकुलम् वायुवेगसमाधूतम् पन्ननघैरिव सागरम् या हि वैश्रवणे लक्ष्मी या चन्द्रे हरिवाहने स रावणगृहे सर्वा नित्यमेवानपायिनी या च रज्ञा कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वा बुद्धिरक्षो गृहेष्विह तस्य हर्मस्य मध्यस्थं वेश्मचान्युत्सुनिर्मितं बहुनिर्यूह संकीर्णं ददर्श पवनात्मजः ब्रह्मणोऽर्थे कृतं दिव्यं दिवि यद्विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितं परेण तपसा लेभे यत्कुबेरपितामहत् कुबेरमोजासा जित्वा लेभे तद्राक्षसेश्वर इहामृगसमायुक्तैः कार्तस्वरहिरण्मयैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया मेरुमन्दारशङ्काशैर्उल्लिखद्भिरवाम्बरम् कूटागारैः शुभाकारैः सर्वतः समलङ्कृतम् ज्वलनार्कप्रतीकाशं सुकृतं विश्वकर्मणा हेमसोपानसंयुक्तं चारुप्रवरवेदिकम् जालावातायनर्युक्तं काञ्चनैस्फाटिकैरपि इन्द्रनीलमहानीला मणिप्रवरवेदिकम्
विद्रुमेण विचित्रेण मणिभिश्च महादनैः निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितम् चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तम् आदित्यतरुणोपमम् कुटागैर्वराकारैर्विविधैः समलङ्कृतम् विमानं पुष्पकं दिव्यम् आरुरोह महाकपिः तत्रस्तः सतधा गन्धम् पानभक्षान्न सम्भवम् दिव्यं समूर्चितं जिघ्रत् रूपवन्तमिवानिलम् सगन्धस्तं महासत्त्वं बन्धुर्बन्धुमिवोत्तमम् इत हेहित्युवाचेव तत्र यत्र स रावणः ततस्तां प्रसिद्धस्थालां ददर्श महतीं शुभाम् रावणस्य मनः कान्तां कान्तामिव वरस्त्रियं मणिसोपानविकृतां हेमजालविभूषितां स्फाटिकैरावृततलां दन्तां तरितरूपिकां मुक्ताभिश्च प्रवालैश्च रूप्यचामीकरैरपि विभूषितां मणिस्तम्भैः सुबाहुस्तम्भभूषितां समैर्वृजुभिरुच्चैः समन्तात् सुविभूषितैः स्तम्भैः पक्षैरिवात्युजुच्चैः दिवं सम्प्रस्थितामिव महत्याकुतयास्तीर्णां पृथ्वी लक्षणाङ्कया पृथ्वीमिव विस्तीर्णां सराष्ट्र गृहमालिनीं नादितां मत्तविहगैर्दिव्यगन्धादिवासितां पर्याच्यस्तरणोपेतं रक्षोदीपनिषेवितां धूम्रामगुरधूपेन विमलां हंसपाण्डुरां चित्रां पुष्पोपहारेण कल्माषीमिव सुप्रभां मनः संह्लादजननीं वर्णस्यापि प्रसादिनीं तां शोकनाशनीं दिव्यां श्रियः सञ्जनीनिमिव इन्द्रियातैस्तु पञ्चभिरुत्तमैः तर्पयामास मातेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयम् इन्द्रस्येयं पुरी भवेत् सिद्धेर्वयं पराहि स्यात् इत्यमन्यत मारुतिः प्रज्ञायते वा पश्यत् प्रदीपान्तस्तत्र काञ्चनान् धूर्तानिव महाधूर्तैर्देवनेन पराजितान् दीपानां च प्रकाशेन तेजसा रावणस्य च अर्चिर्भूर्भूषणानां च प्रदीप्तेवाभ्यमन्यत ततो पश्यत् कथासीनं नानावर्णाम्बरस्रजं सहस्रं वरनारीणां नानाविशेषविभूषितं परिवृत्तेऽर्धरात्रे तु पाननिद्रावशं गतं क्रीडितो पर्वतं रात्रौ सुषुप्पा बलवत्तदा तत्प्रसुप्तं विरुरचे निशब्दान्तरभूषणं निशब्दहंसभ्रमरं यथा पद्मवनं महत् तासां संवृत्तदन्तानि मीलिताक्षाणि मारुतिः अपश्यत् पद्मगन्धिनी वदनानि सुयोषितां प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव बुभुस्तथा इमानि मुखपद्मानि नियतं मत्तषट्पदा अम्बूजानीव पुल्लानि प्रार्थयन्ति पुनः पुनः इति चामन्यत्त श्रीमान् उपपत्या महाकपिः मेनेहि गुणतस्तानि समानि सलिलोद्भवैः सा तस्य शुशुभे शाला ताभिस्त्रीभिर्विराजिता
शारदीव प्रसन्नाद्यौ ताराभिरविशोभिता स च ताभिः परिवृत्तः शुशुभेर्राक्षसाधिपः यदा षूढुपतिः श्रीमान् ताराभिरविसंवृतः याच्चवन्तीम्भरातारा पुण्यशेषसमावृताः इमाः सस्तङ्गातः कृत्स्ना इति मेने हरिस्तदा ताराणामिव सुव्यक्तं महतीनां शुभार्चिषां प्रभावर्णप्रसादाच्च विरेजुस्तत्र योषितां व्यावृत्तगुरुपीनस्रकं प्रकीर्णवरभूषणाः वा पानव्यायामकालेषु निद्रापहृतचेतसः व्यावृत्ततिलका काचिद्धुत् प्रान्तनूपुराः पार्श्वे गलितहारा च काचित् परमयोषितः मुक्ताहारवृत्ता चान्या काचित् विसत्रवाससः व्याविद्धसानादामा किशोर्य इव वाहिताः सुकुण्डलधरा चान्या विच्छिन्नमृद्धिस्रजः गजेन्द्रमृदिता पुल्लालता इव महावने चन्द्रांशुकिरणाभाच्च हाराकाशाञ्चिदुत्कटाः हंसा इव बभुः सुप्तास्तनमध्येषु योषिताम् अपरासां च वैढूर्या कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासं चक्रवाका इवाभवन् हंसकारण्डवाकीर्णा चक्रवाकोपशोभिताः आपगा इव ताराजो जगनैः किङ्किणी जालसङ्कोशाता हैम विपुलाम्बुजाः आवग्राहयस्तीर्था सुप्ता नद्य इवा बभूः मृदश्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानिव शुभो भूषणराजयः अंशुकान्ता चाकाशाञ्चित् मुखमारुतकम्पिताः उपर्युपरवक्त्राणां व्यादुयन्ते पुनः पुनः तां पताका इवोद्धूता पत्नीनां रुचिरप्रभाः नानावर्णसुवर्णानां वक्त्रमूलेषु रेजिरे वबल्गुच्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषां मुखमारुतसंसर्गात् मन्दं मन्दं सुयोषितां सर्करास्नवगन्धैश्च प्रकृत्या सुरभिः सुखः तासां वदन निःश्वासः शिशेवे रावणं तदा रावणानशङ्काच्च काचिद्रावणयोषितः मुखानि स्म सपत्नीनाम् उपाजिघ्रन् पुनः पुनः अत्यर्थं सक्तमनसा रावणेतावरस्त्रियः अस्वतन्त्राः सपत्नीनां प्रियमेवाचरंस्तदा बाहुनोपनिधायान्या परिहार्य विभूषितान् आशुङ्कानि च रम्याणि प्रमदास्तत्र शिष्यरे अन्या वक्षसि चान्यासा तस्या काचित् पुनर्भुजम् अपरा त्वङ्कमन्यास्यास्तस्याच्चप्यपरा भुजौ ऊरुपार्श्वकटिपृष्ठम् अन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्गा मदस्नेहवशानुगाः अन्योन्यभुजसूत्रेण स्त्रीमाला ग्रथिता हि सा मालेव ग्रथिता सूत्रे शुशुभे मत्तषट्पदा लतानां माधवे मासी पुल्लानां वायुसेवनात् अन्योन्यमाला ग्रथितं संसक्तु कुसुमोच्चयम् व्यतिवेष्टितसुस्कन्धम् अन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतं स्त्रीवनं रावणस्य तत्
उचितेष्वपि सुव्युक्तं न दशां योषितां तदा विवेकस्य आधूतं भूषणाङ्गाम्बरस्रजां रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीप प्रैक्षान्तनिमिषा इव राजर्षि पितृदैत्यानां गन्धर्वाणां च योषितः राक्षसानां च या कन्या तस्य कामवशं गता युद्धकामेन तः सर्वा रावणेन हृता स्त्रियः समदामदनेनैव मोहिता काचिदागताः न तत्र काचित् प्रमदा प्रसह्या वीर्योपपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वा विना वरार्हा जनकात्मजां ताम् न चाकूलीना न चाहीनरूपा न दक्षिणा नानुपुचरायुक्ता भार्या भवतस्य न हीनः सत्त्वा न चापि कान्तस्य न कामनीया बभूवा बुद्धिस्तु हरीश्वरस्य यदीदृशी राघव धर्मपत्नी इमा यथा राक्षसराजभार्या सुजातमस्येति हि स्वादुबुद्धेः पुनश्चचो चिन्तयादात्तरूपा ध्रुवं विशिष्टा गुणतो हि सीता अधायमस्यां कृतावानमहात्मा लङ्केश्वर कष्टमानार्यकर्म इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 9मः सर्गः।